घोषाय कृन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः ॐ नमः शिवाय नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निसर्गिणे स्तेनानां पतये नमो नमो निसर्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चने परिवञ्चने स्तायूनां पतये विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीरुद्राय नमः। नमः शिवाय। ओम आपातालनभस्थलान्तभुवनं ब्रह्माण्डमाविस्फुरज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दु वान्तामृतैः अस्तोकाप्लुतलोकमीशमनिसमृद्रानवाकाञ्चबन्ध्या ये दीप्सते सिद्धये धृतिपदं विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहा हिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षभूषाः प्रणतभयहराः शाम्भवाः मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ नमः शिवाय। ॐ शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भवश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीलञ्च मे लयश्च महदञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवानुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुषा च मे सुदिनञ्च मे। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमः शिवाय। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यात इष शिवतमा शिवं बभूव ते धनुः शिवा शरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरापातकाकिनी यामस्तनुभाषन्तमया गिरिशन्ताभुजाकशीः यामिषुङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरुमाहि पुंसि पुरुषं जगतु शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिच्छदत यक्ष्मगुं सुमना असतु अध्यवोचदधिवक्ता प्रथमो दैव्यभिषतु ह्रीगुश्च सर्वाञ्जभयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः मङ्गलः ये चैमागुं रुद्र अभितो दक्षश्रुताः सहस्र सोवैष्गुम्हेड ईमहे असौ यो वसर्पतिनीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्ट्वा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्ते ह्यो करन्नमः प्रमञ्च धन्वनस्तवमभयोरात्रियोर्ज्यां याश्च देहस्त इषवः पराता भगवो वपा अवतत्यधनुस्त्वं सहस्राक्षसते शुभे निशीर्य शल्यानां मुखा शिवो न स्मना भवा विच्यन्धनप्रवर्धिनो संयोगानवागुं पुता अनेशन्नस्येषव आभुरस्य न संयथिः जाते हेतर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजात् नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वने प्रते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यक्षुधिस्तवारे अस्मन्निधे हितम्। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो बभ्रुषाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मंत्रिणे वानिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः
उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेर्वे परिचरायारण्यानां पतये नमो नमः श्रुताविभ्यो जिघागं सद्भ्योऽष्टतां पतये नमो नमो सिमभ्यो नक्कञ्जरभ्यो प्रवृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमभ्यो धन्वाभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आगच्छद्भ्यो सृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्येभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठिभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याघ्रीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुं हतिभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलानेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयेभ्यः स्वनेभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः ओं नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कवर्धिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शतविष्टाय च नमो मेघष्टमाय च यशुमते च नमो तपस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजुराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अगर्भाय च नमो जघन्याय च बुद्धिन्याय च नमः सोभ्याय च प्रतिसत्याय च नमो याम्याय च क्षेम्याय च नमः रुद्रत्याय च तुल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च पक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आसुरथाय च नमः शूराय च अवभिन्दते च नमो ब्रह्मणे च वरोधने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो धुन्धुभ्याय च हनन्याय च नमो धृष्णवे च ब्रह्मसाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च सुधिमते च नमस्तीक्ष्णे च युधने च नमस्वायुधाय च सुधन्वने च नमः स्तुत्याय च वक्त्याय च नमः काट्याय च नीप्याय च नमः सूत्याय च सरस्याय च नमो नाट्याय च विशुद्धाय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च कप्याय च नमो वाक्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हमीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोद्भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रद्रणाय च उत्तरणाय च नमः आतार्याय च वात्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाक्याय च नमः एरण्याय च प्रवथ्याय च नमः किगुंशलाय च क्षयनाय च नमः कवर्तिने च पुलस्तये च नमः गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च परेष्ठाय च नमो हृदयाय च नमेष्ट्याय च नमः पापुंसत्याय च रजस्याय च नमः षष्ट्याय च हृत्याय च नमः लोप्याय च लोप्याय च नमः ऊर्व्याय च सूर्याय च नमः प्रण्याय च वर्णशक्याय च नमो वगरमाणाय च मृघ्नते च नमः आख्यते च प्रख्यते च नमो कृकेभ्यो देवात्म हृदयेभ्यो नमो विक्षेणकेभ्यो नमो वचनवत्केभ्यो नमः अनुरहतेभ्यो नमामिवत्केभ्यः ॐ द्रापयन्धस्पदे दरिद्रन्नेलरोहिता ईशां मृषाणामेषां पशूनामापेर्मारोमो तेषां किञ्चनामो याते रुद्रशिवा तमो शिवा विश्वा भेषजी शिवा रुद्रस्य भेषजी तया नो नृजीवसे मातुं रुद्राय तपसे कवर्तिने क्षयद्वीराय
प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मरणातरं मृडानार्द्रातरामयस्वरधिक्षयद्वीराय नमसाङ्घे मते यच्छञ्चयोश्चमराय जयविटातस्यामतवृत्रप्रणीतो मानो महान्तमुतमानो भगवमानो क्षन्त उतमानो क्षितं मानोऽवधीपितरमोतमातरं प्रजामानस्तनुवारुद्रदेशः मानस्त्वकेतरयेमान आयुष्मानो गोषुमानो अश्वे शरीरशः विरान्मानो रुद्रभावितावधिरवस्मन्तो नमसाभिधेमते आरात्ते गोघ्न उतपूर्वशघ्ने क्षयद्वीराय सुन्नमस्मेते अस्तु रक्षाचलाजदेव प्रोक्तशासन शर्म यच्छ विवर्भाः सहिष्णुगतसनैवानं मृगं न भीमं पात्रं कुलमृडाचरित्रे द्रस्तवान् अन्यन्ते अस्मन्निमपन्तसेनाः वर्णो रुद्रस्य हेतुर्प्रणक्तु परित्रेषस्य धर्मतिरखायो हवत्सरामधवभ्यस्तुनश्व मेघवस्तवकायतनयायमृडया मेघश्चमशिवतमशिवो न सुवना भवा प्रमे वृक्ष आयुधर्निधाय कृत्यम्बसान आचरपिनाकमिद्ददाचरीतिर्दल्लोहितर्मस्तेऽस्तु भगवः यास्ते सहस्रमेतयो न्यमस्मन्निमबन्धुताः सहस्राणि सहस्रथा बाहुवस्तव हेतयः तासामीशान भगवः पराचीनामखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याः तेषां सहस्रयोजरेव धन्वान् धन्मसि अस्मिन्मह्यर्नवेन्तरिक्षे भवाधिनीलग्रीवा श्रीकण्ठा सर्वाधः क्षमाचरः नीलग्रीवा श्रीकण्ठा देवगुं रुद्रावसृताः ये वृक्षे नीलग्रीवावलोहिताः ये भूतानां मधिर्तयो शिखासकवर्धनः ये अन्येषु विविध्यन्ति पात्रेषु विमुदोजनानो ये पथाम्बथरक्षयाय वृदायुर्यथाः ये दीर्घानि प्रचरन्ति सकामं संगिणः य एतावन्तश्च भूयागुंसस्तदिशो रुद्रावितस्थले तेषागुं सहस्रयोजने वधन्वान् धन्मसि नमो रुद्रेभ्यो ये पृथिव्यान्येऽन्तरिक्षे ये दुर्येषामन्नं वातो वरुषमिषवस्तेभ्यो दशप्राचीर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोऽध्वास्तेभ्यो नमस्ते न मृडयन्त ते यन्विष्मो यस्तनो द्वे स्थितं भोजभे तथामित्रयं वपेयजामहे सदग्धिं पुष्टिवर्धनमर्वातमिव बन्धनान् मृत्योर्मुक्षीयमामृता दुर्येते सहस्रमयतं पाशा मृत्यो मर्त्याय हन्तवेदान् यज्ञस्य मायया सर्वान्नवयजामहे मृत्यवे स्वाहा प्राणानां निरन्धरसुरद्रोमान् शान्तकः तेनान्नेन प्यादि स्वा नमो रुद्राय विष्णवे मृत्युर्मे पाहि ओम अग्ना विष्णु सतोषमे मार्धन्त वाङ्गिरः युम्नैर्वाचे भ्रागतं वाजश्च मे प्रसवश्च मे मृगिदश्च मे प्रसिद्धिश्च मे भीतिश्च मे प्रदुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शिवश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च माभीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे ओजश्च मे साहश्च मे आयुश्च मे धरा च मे आत्मा च मे तनुश्च मे शर्म च मे ब्रह्म च मे इन्द्रियाणि च मे स्थानि च मे प्रभुंसि च मे शरीराणि च मे ओम नमः शिवाय जयश्चेन जमाधिपत्ये च मे मंगलश्च मे दामश्च मे मश्च मे प्रश्च मे जयमा च मे महिमा च मे वरिमा च मे वृद्धिमा च मे वृष्मा च मे द्राभ्या च मे वृद्धं च मे उद्दिष्ट मे सत्यं च मे श्रद्धा च मे जगत् च मे धनं च मे वसश्च मे कुशिश्च मे क्रीडा च मे मोदश्च मे दातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुमथं च मार्गं च मार्धिश्च मे क्लुप्तं च मे क्लुप्तश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे न कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भवश्च मे द्रविणं च मे नन्दा च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुष्ट मे परसुश्च मे सेरं च मे रजश्च मर्दं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुखं च मे शकिनं च मे सुषा च मे सुदिनं च मे ओम शान्ति शान्ति शान्तिर्भूत च मे समृता च मे विजश्च मे रसश्च मे कृतं च मे च मे सिद्धिश्च मे समीलिश्च मे गृहिश्च मे वृष्टिश्च मे चैत्रं च अभ्युज्यं च मे विजिश्च मे नायश्च मे पुष्टं च मे पुष्टिश्च मे भोज मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षुदिश्च मे भूयवाश्च मे अन्नं च मे क्षुच्च मे प्रियहयश्च मे यवाश्च मे माशाश्च मे तिराश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गश्च मे नवश्च मे श्यामाकाश्च मे निवाराश्च मे अस्मा च मे मृत्तिका च मे गर्गश्च मे पर्वताश्च मे स्कताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे ध्रुवश्च मे श्यामं च मे लोहं च मे अग्निश्च महापश्च मे विरुधश्च मे ओषधयश्च मे कृष्णपक्ष्यं च मे कृष्णपक्ष्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इदिश्च मे गिदिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे
सरस्वती च महेन्द्रश्च मे पूषा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे मित्रश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे त्वष्टा च महेन्द्रश्च मे धाता च महेन्द्रश्च मे विष्णुश्च महेन्द्रश्च मे अश्विनौ च महेन्द्रश्च मे मरुतश्च महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महेन्द्रश्च मे अन्तरिक्षं च महेन्द्रश्च मे यौश्च महेन्द्रश्च मे दशश्च महेन्द्रश्च मे मूर्धा च महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे अगुंसश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च वागुंसश्च मे तर्यामश्च महेन्द्रवायवश्च मे मैत्रा वरुणश्च अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च आग्रयनश्च मे वैश्वदेवश्च मे धर्वश्च मे वैश्वानरश्च मद्विग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे महेन्द्रश्च महादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे वाक्रीवतश्च मे हारयोजनश्च मे विद्धमश्च मे बर्हिश्च मे वेदश्च मे धिष्णयाश्च मे सृतश्च मे चमसाश्च मे ग्रावाश्च मे स्वरवश्च उपरवाश्च मे धिशवने च मे द्रोणकलशश्च मे वायुर्याश्च मे पूजपुश्च महाधवनयश्च माग्नेयश्च मे हवृद्धाश्च मे गृहाश्च मे सदश्च मे प्रोडाशाश्च मे वचदाश्च मे वृथश्च मे स्वदाकारश्च मे अग्निश्च मे घर्मश्च मे ओम शांति शांति शांतिः। ओम नमः शिवाय। ओम दक्षिण्योरावृणीमहे गातं यज्ञाय गातं यज्ञपतये देवी स्वस्तिरस्तिरः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं चिताभेषजं सिन्नोऽस्तिद्विपदे सुञ्जदुष्पदे ओम शान्तिः शान्तिः शान्तिः। सहस्रशीर्षात् सहस्राक्ष सहस्रवाक्सभवनं विश्वदावृत्प्राप्तिदुश्चतुषां एवेदं सर्वं यद्भूतं यच्चमव्यम् उदाहरणतत्त्वस्येषा महायदन्नेनातुरवहते तावानस्य महिमातोज्यायाविष्टपुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वपुरुषः पादोऽस्येह भवात् पुनः तथा विश्वम्यक्रामदशासनानशनेभिः तस्मात् विराटजायिता विराजोऽभ्यपुरुषः सदात्वाक्यरक्षिताविष्टात् भूमिः मथ प्रहायत्पुरुषेण हविषा देवा यज्ञमतं तथा वसन्तो अस्य सीदाच्यन्द्रियष्मैथमश्रद्धभिः सप्तास्यासन् परिधयः सप्तसमिधः कृताः देवायज्ञं तन्दानाः अवध्वनन् पुरुषं पशुं तं यज्ञं बर्हिष प्रोक्षन्नो वृषं जातमग्रतः तेन देवाय तन्ता साध्याश्रयश्चये तस्मात् यज्ञात् सर्वतः संभृतं प्रसदाक्षं वसूरुस्तादश्चक्रे वा यज्ञानारण्यान्द्राण्याश्रये तस्मात् यज्ञात् सर्वतः अर्धस्सामानजिज्ञरे छन्दाकं सजिज्ञरे तस्मात् यजुस्तस्मात् जायता तस्मात् स्वाजायन्ता एके च भयान्तः गावो हजिज्ञरे तस्मात् जाता आजावयः यत्पुरुषं यदधो गदधाप्यकल्पयनो खङ्किमस्य गौबाहु ताभूरुपादाक्ष्येते ब्राह्मणोऽस्य मुखनासेत् बाहुराजन्यः कृतः ऊरु ततस्य यद्वैश्यः भ्यां शूद्र अजायता चन्द्रमामनसो जातः चक्षो सूर्यो अजायता मुखादुन्द्रश्चाग्निश्च प्राणाद्वायुरजायितानाभ्यासेदन्तरिक्षं शीर्ष्णो यौ समवर्तताभ्यां भूमृगशस्रोत्रात् तथा लोकागुम्भकल्पयन्न वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु वारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भृमध्नुयतास्ते धाता प्रस्ताद्यमदाचहार शक्रः प्रविद्वान् पुरुषशस्त्रस्रः तमेवं विद्वान् अमृत यः भवतीनां यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवास्तान् धर्मान् प्रथमान्या सन्देहनात्म महिमानस्य चिन्तयत्र पूर्वे साध्याः सन्ति देवाभ्यः सम्भूतः पृथक्वेदसाच्च विश्वकर्मणः समवर्तताधीतस्य त्वष्टा विदधत्रोपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृतः पूतिराण्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः जायमानो बहुधा विजायते तस्य धीराः प्रजानन्तो योनिं मरीचीनामदमिच्छन्ति वेधसहायो देवेभ्यः आतपदेयो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणं जनयन्तः देवाग्रे ततः प्रपन्यस्त्वैवं ब्राह्मणोऽद्या तस्य देवा असनवशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे वार्ष्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा ओम शान्तिः शान्तिः शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वा पुंसस्तनूभिः व्यशेम देवहितं यदायुः
स्वस्ति न इंद्र वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु ओम शांति शांति शांतिः नमो ब्रह्मणे नमो अस्तमग्नये नमः पृथिव्यै नमः ओषधिभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ओम शांति शांति शांतिः ओम पृथिवी शांता साग्निना शांता सामे शांता शुचकं शमयतु अंतरिक्षं शांतं तद्वायुना शांतं तन्मे शांतं शुचकं शमयतु द्यौः शांता सादित्येन शांता सामे शांता शुचकं शमयतु पृथिवी शांतिरन्तरिक्षं शांतिर्द्यौः शांतिर्दिशः शांतिरवान्तర दिशा शांतिरग्नि शांतिर्वायुः शांतिरादित्यः शांतिश्चन्द्रमा शांतिर्नक्षत्राणि शांतिरापः शांतिरौषधयः शांतिर्वनस्पतयः शांतिर्गौः शांति प्रजा शांतिरश्वः शांति पुरुषः शांतिर्ब्रह्म शांतिर्ब्राह्मणः शांति शांतिरेव शांति शांतिर्मे अस्तु शांतिः ओम सत्वा संचा विजुषा प्रजामायुद्धं च ओम शांति शांति शांतिः शन्नो मित्रस्सं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओम शांति शांति शांतिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांतिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांतिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांतिः ओम येते सहस्रमयितं वाशामृत्याय हन्तवे तान् यज्ञस्य मायिगा सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिर्सुरुद्रोमा विशान्तकः तेनान्नेनाप्यायुस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो सर्वापमृत्युर्नश्यत्यायुर्वर्धताम् ओम शांति शांति शांतिः ओम जातवेदसे सुनवाम सोममराति यतो निदहातवेदः सुनः पुरुषदि दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारयानयो अस्मान् स्वस्ति भरति दुर्गाणि विश्वा पूश्च पृथिवी बहुलां न उर्वी भवातोकाय तनया यशयोः विश्वानुना दुर्गः जातवेदः सिन्धं न नावादृताति परिषि अग्ने अत्रिवन्मनसा मृणानोऽस्माकं बोध्यविता तनूनां पृतनाचितपुंसः मानमुग्रमग्निकुम्भवेम परात् सतस्थातु सनः परुषदिति दुर्गाणि विश्वाक्षावद्देवो अतिदुरितात्यग्निः प्रत्रोषिकमीड्यो ध्वरेशसनाच्च चानुज्ञश्च सत्सी स्वाञ्चाग्ने तनुवं पिप्रजस्वास्मभ्यं च सौभगमायतस्वा गोभिर्जुष्टमय ज्योतिषिक्तन्तवेन्द्र विष्णोर्णसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकयमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयातु ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि रुद्राय नमः आभरणं समर्पयामि कालाय नमः कन्धान् धारयामि कलविकरणाय नमः
अक्षतान् समर्पयामि बलविकरणाय नमः पुष्पं समर्पयामि बलविकरणाय नमः पुष्पं समर्पयामि ओम भवाय देवाय नमः ओम सर्वाय देवाय नमः ओम ईशानाय देवाय नमः ओम पशुपतेर्देवाय नमः रुद्राय देवाय नमः ओम उग्राय देवाय नमः ओम भीमाय देवाय नमः ओम महतो देवाय नमः ओम भवस्य देवस्य पत्न्यै नमः ओम सर्वस्य देवस्य पत्न्यै नमः ओम ईशानस्य देवस्य पत्न्यै नमः ओम पशुपतेर्देवस्य पत्न्यै नमः ओम रुद्रस्य देवस्य पत्न्यै नमः ओम उग्रस्य देवस्य पत्न्यै नमः ओम भीमस्य देवस्य पत्न्यै नमः ओम महतो देवस्य पत्न्यै नमो नमः नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शब्दाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम शांति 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 ओम बलाय नमः ओम श्री रुद्राय नमः ओम बलाय नमः धूपमाघ्रापयामि बलप्रमथनाय नमः प्रत्यक्षा दीपं दर्शयामि धूपदीपान्तरे श्रीरुद्राय नमः शुद्ध आचमनीयं समर्पयामि नमः अथ नैवेद्यं श्रीरुद्राय नमः श्रीरुद्राय नमः नैवेद्यं ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन प्रसञ्जामि अमृतमस्तमृतोत्तरमसि श्रीरुद्राय नमः श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः नारिकेलचक्रपूर्वता शुष्कखज्जूरसहिता कदलीफलान् निवेदयामि ओम प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये पानीं समर्पयामि अमृताभिधामसूत्रावसनं समर्पयामि हस्तोपदवृक्षामुखे सिद्ध आचमनीयं समर्पयामि श्रीरुद्राय नमः मनोन्मनाय नमः उपशुद्ध्यर्थं ताम्बूलं समर्पयामि चरवनानन्तरे शुद्ध आचमनीयं समर्पयामि अघोरेभ्यः इति नीराजनम् ओम अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ओम सम्राजं च विराजं च भिश्रीयाचनो गृहे लक्ष्मीराष्ट्रस्य यां खेतया मासगं सृजामसि ओम श्रीरुद्राय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः श्री पार्वती परमेश्वरी श्री पाताल भोगेश्वर स्वामिने नमो नमः कर्पूरानन्दमङ्गलदिव्य वैभव नीराजनन्दर्शयामि नीराजनान्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव हर लक्ष्मी रमण वरद गोविन्द गोविन्द श्री परमेश्वरी समेत आकार भोगेश्वर स्वामिने नमो नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् वेदोक्त दिव्य सुवर्णमंत्र पुष्पांजलि समर्पयामि ईशानस्सर्व विज्ञानाधीश्वर सर्वभूतानां ब्रह्माधिपतिर् ब्रह्मणोऽधिपतिर् ब्रह्मा शिवो मे अस्तु सदा शिवो श्रीरुद्र श्रीरुद्राय नमः पाताल भोगेश्वराय नमः कृतयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्वनां पतये नमः ओम नमः शिवाय नमः सहमानाय व्याधिर आव्याधिनीनां पतये नमो नमः ककुभाय निसर्गिणे स्तेनानां पतये नमो नमो निसर्गिण विशुद्धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीरुद्राय नमः।
ఓం ఏకదంతాయ నమః, ఓం కపిలాయ నమః, గజకర్ణకాయ నమః, ఓం లంబోదరాయ నమః, ఓం వికటాయ నమః, విఘ్నరాజాయ నమః, అంగనాధిపాయ నమః, ఓం ధూమకేతవే నమః, అంగనాధ్యక్షాయ నమః, ఫాలచంద్రాయ నమః, ఓం గజాననాయ నమః, వక్రతుండాయ నమః, శూర్పకర్ణాయ నమః, ఓం హేరంబాయ నమః, స్కందపూర్వజాయ నమః, సర్వసిద్ధిప్రదాయకాయ నమః. ఓ భూర్భువస్సువరాప ఓం తయే నమో నమః. అలంకరణార్థాక్షతైః పుష్పైః పూజయా. శ్రీరుద్రాయ నమః. పాతాళభోగేశ్వరాయ నమః. పాతాళభోగేశ్వర స్వామినః పార్వతీ పరమేశ్వరి సమేత ఆలయ పరివారాధిష్టాన దేవతా సమేత శ్రీ మౌద్గల్య మహర్షిణః శ్రీ పాతాళభోగేశ్వర స్వామినే నమో నమః. శ్రీరుద్రాయ నమః. ఓం स्वामिनः त्रयम्बकेन जामहे सुगन्धिं पुष्टिवर्धनं मृवार्कमिव बन्धनान् मृत्योर्मुक्षीयमामृताः स्थापनमुद्रान्तर्शयित्वा ॐ पीठमध्याधारशक्ये नमः. कूर्माय नमः, वराहाय नमः, अनन्ताय नमः, दिग्गजेभ्यो नमः, प्राक्द्वारे द्वारश्री नमः, धात्रे नमः, धात्रे नमः, दक्षिणद्वारे द्वारश्री नमः, चण्डाय नमः, प्रचण्डाय नमः, पश्चिमद्वारे द्वारश्री नमः, बलाय नमः, प्रबलाय नमः, मध्ये उत्तरद्वारे द्वारश्री नमः, बलाय नमः, प्रबलाय नमः, मध्ये चक्षक्ये नमः, मायाशक्ये नमः, क्रियाशक्ये नमः, दुर्गाय नमः, गणपतये नमः, क्षिञ्चेत्रभागं मध्ये श्वेतद्वीपाय श्वेतद्वीपमध्ये कल्पवृक्षाय नमः. कल्पवृक्षस्याधस्तादत्र सिंहासनाय नमः. सिंहासनमध्ये श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिने नमो नमः. ओम श्री रुद्राय नमः. त्र्यम्बकेन यजामहे सुगन्धिं पुष्टिवर्धनं मृत्योर्मुक्षीयमामृताः मृत्योर्मुक्षीयमामृताः स्वामिनः सद्योजातं प्रपद्यामि इत्यावाहयामि. ओम सद्योजाताय वै नमो नमः इत्यासनं समर्पयामि. भवे भवेन श्रीरुद्राय नमः. पादयोः पाद्यं समर्पयामि. अतिभवे भव स्वामांस्तयोर्घ्यं समर्पयामि. भगवद्भवाय नित्याचमनीं समर्पयामि. वामदेवाय नमः. स्नानं समर्पयामि. ज्येष्ठाय नमः. वस्त्रं समर्पयामि. श्रेष्ठाय नमः. उपवीतं समर्पयामि. रुद्राय नमः. आभरणं समर्पयामि. ओम श्रीकालाय नमः. ओम श्रीकालाय नमः. गन्धान् धारयामि. कालाय नमः. गन्धान् धारयामि. कलविकरणाय नमः. ओम इत्यक्षतान् समर्पयामि. ओम भवाय देवाय नमः. सर्वाय देवाय नमः. ईशानाय देवाय नमः. वैश्वदेवाय देवाय नमः. रुद्राय देवाय नमः. उग्राय देवाय नमः. भीमाय देवाय नमः. देवाय नमः. ओम श्रीरुद्राय नमः. ओम बलाय नमः. ओम श्रीरुद्राय नमः. ओम बलाय नमः. परिमलधूपमाघ्रापयामि. ओम यत्पुरुषं यतधोगतधाव्यकल्पयन्नमुखं किमस्य कौ बाहु कागुरु पादावक्ष्येते. ओम ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः वद्भ्यागुं शूद्रो अजायत. श्रीरुद्राय नमः. ओम बलाय नमः. दीपं दर्शयामि. साक्षात् प्रत्यक्ष दीपं दर्शयामि. बलप्रमथनाय नमः. साक्षात् प्रत्यक्ष दीपं दर्शयामि. सर्वभूतदमनाय नमः. काले नैवेद्यम् नमः. ओम अथ नैवेद्यम् दुर्गादेवस्थितिमेधियजनः प्रचोदयातु. सत्यं वर्तेन प्रसञ्चामृतं संकृतवस्त्रमसि श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिने नमो नमः. अदलीफलपूर्वक नारिकेलशुक्रान् निवेदयामि. प्राणाय स्वाहा. पानाय स्वाहा. ज्ञानाय स्वाहा. दानाय स्वाहा. स्मानाय स्वाहा. मध्ये मध्ये पानीयं समर्पयामि. अमृताभिधानं सततभोजनं समर्पयामि. हस्तपादौ प्रक्षाल्य मुखे शुद्ध आचमनीयं समर्पयामि. मनोन्मनाय नमः. श्री पार्वती परमेश्वरी समेत पातालभोगेश्वर स्वामिने नमो नमः. ताम्बूलं समर्पयामि. सर्वनामन्तरं शुद्ध आचमनीयं समर्पयामि. अथ नीराजनम् पातालभोगेश्वर स्वामिने शुद्धाचमनीयं समर्पयामि. नमस्करोमि. हर नमः पार्वतीपतये. हर हर महादेव. हर लक्ष्मीरमणवरद गोविन्द गोविन्द. ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयातु. श्रीरुद्राय नमः. वेदोक्तदिव्यसुवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि. ओम ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म
शिवमेऽस्तु सदा शिवमात्मप्रदक्षिणपूर्वक नमस्कारान् समर्पयामि नेन श्रीरुद्रप्रीतया अर्चनं कृतवान् सर्वात्मकफलं श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिनः दिव्यचरणारविन्दार्पितमस्तु अनेन पुनः पूजां दृश्ये ओम श्रीरुद्राय नमः ओम सद्योजातप्रपद्यामि इत्यावाहयामि सद्योजाताय वै नमः प्रत्यासनं परं भवेन इति पादयोः समर्पयामि भवेत् भवस्वामस्ति अर्घ्यं समर्पयामि भगवद्भवान् इत्यात्मने समर्पयामि देवाय नमः श्रीरुद्राय नमः ओम विग्रहदेवनमस्ते भगवायास्ते शास्त्रमेतयाम्यस्मन्नेव बन्धुताः श्रीरुद्राय नमः श्रीरुद्रस्यानुष्ठच्छन्दः चन्द्रसमूर्तिस्वरूपो योऽसावादित्यः पवनपुरुषस्य राधिकाग्निकरतसारमायां कायागं श्रीरुद्राभिषेकेन योगः ओम सकलस्य श्रीरुद्राध्याय यस्या श्रीरुद्रो देवतायिका गायत्री छन्दः तिस्रः प्रभः तस्यः पङ्क्तयः सप्तानुष्ठुभः विवेचन्त्य परमेश्वरी श्री पार्वती परमेश्वरी समेत पातालभोगेश्वर स्वामिनः प्रीत्यर्थमस्माभिषेकाध्ययन योगः ओम नमः शम्भवे च अग्निहोत्राभ्यङ्गुष्ठाभ्यम योगभवे च दर्शपूर्णमासात्मदर्शनीभ्यर्म चन्द्राय च चातुर्मास्यात्मने मध्यमाभ्यर्म विस्त्राय च निरूढवशमन्धात्मनानामिकाभ्यर्म शिवाय च ज्योतिष्ठमात्मने कनिष्ठिकाभ्यर्म शवत्राय च सर्वप्रतत्वात्मने कदमुष्टाभ्यर्म नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः योगभवे च दर्शपूर्णमासात्मने सरसे स्वाहा नमः चन्द्राय च चातुर्मास्यात्मने शिखाय विश्वमयस्त्राय च निरूढवशमन्धात्मने पूजाय नमः शिवाय च ज्योतिष्ठमात्मने त्रत्रयाय वसुरे शवत्राय च सर्वप्रतत्वात्मनास्त्राय फटु भूर्भुवस्वरबन्धः ध्यानम् ओम आपातालनभस्थलान्तभुवनब्रह्माण्डमाविस्फरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः अस्तोकाब्दतलक्रमीशमनिसमृद्रान्वाकाञ्चबन्ध्यायेदीप्सितसिद्धये धृतिवतम् विप्रभिषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहाभसलहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कबद्धाः कलितशशिकलाश्चण्डको दण्डहस्ताः त्र्यक्षा रुद्राक्षभूषाः प्रणतभयहराः शाम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तसौख्यम् ओम श्रीरुद्राय नमः ओम श्रीरुद्राय नमः ओम शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यतश्च मे भक्तश्च मे द्रविश्च मे यन्ताश्च मे भक्ताश्च मे क्षेमश्च मे धृतश्च मे विश्वश्च मे महश्च मे दूश्च मे ज्ञात्यश्च मे दूश्च मे प्रसूश्च मे वीरश्च मे भयश्च मे अर्धञ्च मे अमृतश्च मे यक्ष्मञ्च मे नामयश्च मे श्रीवादश्च मे दीर्घायुष्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुषाच मे सुदिनञ्च मे ओम शांति शांति शांतिः ओम श्रीरुद्राय नमः ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयातु तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयातु ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषशिवतमा शिवं बभूवते धनुः शिवाशरव्या यात वतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवातन्तमजादिनिसन्ताभुजाकुशीः यामुषिन्दिसन्तहस्ते हर्षस्तरे शिवाङ्गरित्रताङ्कुर्माहि पुंसीः पुरुषं जगतु शिवेन मतसात्वाचरितात्सा वदामसि यथा न सर्वं जगतलक्ष्मगुं सुमना असतु अध्यवोचदधिवक्ता प्रथमो दैर्योऽभिषपु अभिवश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्य मङ्गलः ये चेमागुं रुद्रा अभितो लक्षश्रिताः सहस्र सो वै सागुंहेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुद हार्यः उतैनं विश्वभूतान्य सदृष्ट्वा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च तन्वनस्तवं भयो रात्रियोज्यां याश्च ते हस्त इषवः पराता भगवो वपात् अवतत्यधनुस्वगं सहस्राक्षसते शुभे निशीर्य शय्यानामुखा शिवो न सुमना भवात् विद्यन्धनः कपर्दिना विशल्यो मानवागुम्पुतात् अनेशन्नस्येषव आधुरस्य निशम्यति याते हे सर्वे दृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वकस्त्वम यक्ष
वक्ष्मजा परिभुजा नमस्ते अस्त्वायुधायाना तताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यपिषुधिस्तवारे अस्मन्निधे हितम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्वसीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः ॐ नमः शिवाय नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निसङ्गिने सेनानां पतये नमो नमो निसङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघापुंसद्भ्यो मुष्णतां पतये नमो नमो सिमभ्यो नाट्यञ्चरभ्यो प्रवृन्तानां पतये नमो नमः उष्णीषिने गिरिचराय कुलुञ्चानां पतये नमो नमः ईशुमभ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्धियद्भ्यश्च वो नमो नमः आसीनेभ्यश्च जानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः ॐ नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगनाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयोभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः ॐ नमः शिवाय नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढस्तमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च धिराय च नमः शीघ्र्याय च शीघ्र्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुध्न्याय च
नमः स्वभ्याय च प्रतिसर्ग्याय च नमो व्याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरुधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रभृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमो नाद्याय च वैशन्ताय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रभृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वथ्याय च नमः काट्याय च लीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च भाग्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रभाग्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्ण्याय च नमः पर्ण्याय च वर्णशद्याय च नमो पग्रमाणाय च भिघ्नते च नमः आक्षितते च प्रक्षितते च नमो भक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ॐ द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां वसूनां माभेर्मा रोमो येषां किञ्चन ममतु याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडति वसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतमो मयस्कृतक्षयद्वीराय नमसा विधेमते यच्छं च योऽष्टमुनराय चे पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्धतं मान उक्षन्त मुतमान उक्षितं मानो बभीः पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः मानस्त्वकेतनगे मान आयुषि मानो गोषुमानो अश्वेषरीरिषः वीरान् मानो रुद्रभामितो बधीरहविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उदपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षातुनाथ देव ब्रो यथा च न शर्म यच्छ विबर्हाः स्तुहि श्रुतङ्गर्त सदयुवानं मृगन्न भीम मुपहत्रमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः
परिणोर्द्रस्य हेतुर्वृणक्तवरित्वेषस्य दुर्मतिरखायोः अवस्थिरामथवद्भ्यस्तमश्वभीढ्वस्तकाय तनयाय मृडय मेढस्तम शिवतम शिवो नः सुमना भव परमे वृक्ष आयधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विगृत विलोहितनमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखा पृथ्वी सहस्राणि सहस्रशो ये रुद्राधिभूम्या तेषाकं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपश्रुताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयोऽशिखासक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु भवतो जनानो ये वथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो न शङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषाकं सहस्रयोजने वा धन्वानि तन्मसि ॐ य असौ ॐ सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखा पृथ्वी सहस्राणि सहस्रशो ये रुद्राधिभूम्या तेषाकं सहस्रयोजने वा धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपश्रुताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयोऽशिखासक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु भवतो जनानो ये पथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो न शङ्किनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषाकं सहस्रयोजने वा धन्वानि तन्मसि ॐ नमो रुद्रेभ्यो ये पृथिव्यान्तरिक्षे ये दिव्येषामन्नं वातो वरुषमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते न प्रणयं च तेजं विष्णो यश्च न द्वे स्थितं भो जम्भे दधामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षी यमामृतातु ये ते सहस्रमयुतं वासा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रोमा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ अग्नाविष्णो सजोषसेमा वर्धन्त वाङ्गिरः पुण्यैर्वाजेभिरागतं वागश्च मे प्रसवश्च मे प्रकृतिश्च मे प्रसिद्धिश्च मे धैर्यश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च माधीतिं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे रक्षश्च मे बलं च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे कलुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ॐ नमः शिवाय ध्यैष्ठ्यं च आधिपत्यं च मे मन्युश्च मे भ्रामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राग्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुखं च मे सुपथं च मे अर्थं च माध्यश्च मे गुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे ॐ शं च मे मजश्च मे प्रज्ञं च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे
मे भगश्च मे द्रविणञ्च मे दन्ताच मे धत्ताच मे क्षेमश्च मे घृतश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीरञ्च मे रजश्च महर्तञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ॐ ऊर्च मे सुमृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुच मे सद्धिश्च मे सपीतिश्च मे वृषश्च मे वृष्टिश्च मे जैत्रञ्च मे औद्धत्यञ्च मे रजश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे प्रभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षतिश्च मे पूयवाश्च मेऽन्नञ्च मे क्षुच्च मे बृहदश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नमश्च मे श्यामाकाश्च मे नीवाराश्च मे ॐ शान्तिः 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 ॐ नमः शिवाय तच्छंयोरामृणीमहे गात्रं यज्ञाय गात्रं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्ववञ्जिकातभेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा वृषसहस्राक्षः सहस्रपात् भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष वेदं सर्वं यद्भूतं यच्छभव्यं तामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा तोज्यायागुष्टपुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वौ तैत्पुरुषः पादोऽस्येह भवात् पुरः ततो विश्वं यक्रामतु शासनान शने अभि तस्मात् विराट जायता विराजपुरुषः स जातात्यर्च्यता पश्चात् भूमिमथ पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वतां सन्तस्य सीदाज्यं ग्रीष्म युद्धमशरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबद्धरन् पुरुषं पशुं तयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः अमृतं वृषदाच्यं वसोपस्ताश्चक्रे वायुज्ञानो ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः तस्सामानजज्ञरे छन्दापुंसजज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावो यज्ञरे तस्मात् जाता अजावयः यत्पुरुषं यतधुः कथिताव्यकल्पयन् मुखं किमस्य कौ बाहु का गुरुपादा उच्येते ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः प्रभ्यागुम् शूद्र अजायत चंद्रमा मनसो जातः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रातो तथा लोपागुम् अकल्पयन् वेदाः वेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि चित्यधीरः नामानि कृत्वा भिवतमयदास्ते धाता पुरस्ताद्यमुदा जहारा शुक्रः प्रविद्वान् प्रतिशस्ततस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्देहनातं महिमानस्य चिन्तेऽत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथग्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजान्नमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्य
देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्ववज्जिगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ओम शांति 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 ओम जातवेदसे सुनवाम सोममराति यतो निदः तवेदः सनः परशतति दुर्गाणि विश्वानादेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति भरति दुर्गाणि विश्वा पूश्च पृथिवी बहुलान उर्वी भवातोकाय तनयाय संयोः विश्वाननो दुर्गः जातवेदः सिन्धुं ननाव दुरितातिपरिशी अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तरूणां प्रतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्थातु सनः परशदिति दुर्गाणि विश्वाक्षामद्देव अतिदुरितात्यग्निः प्रद्राशिकमीड्यो अध्वरेषु सरात्सहोता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायदस्व गोभिर्जुष्टमयजो निषिक्तं तवेन्द्र विष्णो रणसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्तान् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयातु भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वागुंसस्तनुभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिश्च नेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 नमो ब्रह्मणे नमो स्वग्नये नमः पृथिव्यै नमो औषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ओम शान्तिः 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 ओम पृथिवी शान्ता शान्तिना शान्ता सामे शान्ता शुचगुं शमयतु अंतरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्यौ शान्तिर्दिशः शान्तिरवान्तर दिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरावः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः ओम सद्वासिंसाम यजुषा प्रजामायुद्धनं ओम शान्तिः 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 ओम शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओम शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं
करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम एते सहस्रमयुतं वासा मृत्युमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे। मृत्यवे स्वाहा मृत्यवे स्वाहा। प्राणानां गृध्रसृद्रोमा विशान्तकः तेरान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो। नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः। गौरीमिमाय शरणानि गच्छत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवसि सहस्राक्षरा परमेद्यमन्न। हर नमः पार्वतीपतये हर हर महादेव हर। ओम नमः शिवाय। श्री रुद्राय नमः। ओम ज्येष्ठाय नमः वस्त्रं समर्पयामि। ओम ज्येष्ठाय नमः वस्त्रं समर्पयामि। ओम श्रेष्ठाय नमः उपवीतं समर्पयामि। श्रेष्ठाय नमः उपवीतं समर्पयामि। ओम रुद्राय नमः आभरणं समर्पयामि। ओम कालाय नमः। ओम कालाय नमः। ओम कालाय नमः गन्धां धारयामि। ओम कलविकरणाय नमः इत्यक्षतां समर्पयामि। ओम भवाय देवाय नमः। ओम सर्वाय देवाय नमः। ओम ईशानाय देवाय नमः। ओम वसुपते देवाय नमः। ओम रुद्राय देवाय नमः। ओम उग्राय देवाय नमः। ओम भीमाय देवाय नमः। ओम महते देवाय नमः। ओम भवस्य देवस्य पत्न्यै नमः। ओम सर्वस्य देवस्य पत्न्यै नमः। ओम ईशानस्य देवस्य पत्न्यै नमः। ओम वसुपते देवस्य पत्न्यै नमः। ओम रुद्रस्य देवस्य पत्न्यै नमः। ओम उग्रस्य देवस्य पत्न्यै नमः। ओम भीमस्य देवस्य पत्न्यै नमः। ओम महतो देवस्य पत्न्यै नमो नमः। ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आकार्याय च लाड्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इर्ण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय चोर्लप्याय च नमः ऊर्व्याय च शून्याय च नमः पर्ण्याय च पर्णशय्याय च नमो पगुरमानाय च विघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो वक्रिकेभ्यो देवानां हृदयेभ्यः नमो क्षीणकेभ्यो देवानां हृदयेभ्यः नमो चिन्वत्केभ्यो देवानां हृदयेभ्यः नमः आनर्हतेभ्यो देवानां हृदयेभ्यः नमः आमीवत्केभ्यो देवानां हृदयेभ्यः। ओम नमः शिवाय। ओम बलाय नमः। ओम बलाय नमः। नमः। प्रत्यक्ष प्रज्वलित दीपं दर्शयामि। प्रत्यक्ष प्रज्वलित दीपं दर्शयामि। धूप दीपान्तरं शुद्ध आचमनीयं समर्पयामि। काले नैवेद्यं ददाति। श्री रुद्राय नमः।
ओम भूर्भुवस्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन प्रसञ्चामृतं समृतोऽवस्त्रमसि। ओम श्री आलय परिवार देवता समेत श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः। कदली फल नारिकेल शकल शुष्क खर्जूरा शुष्क द्राक्षा निवेदयामि। ओम नमः शिवाय। ओम प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा मदानाय स्वाहा समानाय स्वाहा। मध्ये मध्ये पानीं समर्पयामि। अमृतावधान सूत्रापस्मन् समर्पयामि। हस्तपादवृक्षालं मुखे शुद्ध आचमनीयं समर्पयामि। ओम मनोन्मनाय नमः। ओम नमः शिवाय। ओम मनोन्मनाय नमः। श्रीरुद्राय नमः। मनोन्मनाय नमः। ताम्बूलं समर्पयामि। चरवनानन्तरं शुद्ध आचमनीयं समर्पयामि। अघोरेभ्यः इति नीराजनम्। ओम नमः शिवाय। अघोरेभ्यः इति नीराजनम्। नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। ओम नमस्करोमि। श्रीरुद्राय नमः। श्रीरुद्राय नमः। कर्पूरामन्दलदिव्यवैभवनीराजनानन्तरं श्रीरुद्राय नमः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम राजाधिराजाय प्रसक्तसाहिने नमो वै श्रवणाय कुर्महे समेता मानता मतामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्परात्मा तत्सत्यभूतेषु गुहायां विश्वमूर्तिषु त्वयज्ञस्त्वं शक्तारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपोज्य वीरसौमृतं ब्रह्म भूर्भुवस्सुवरम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। वेदोक्तदिव्यस्वर्णमन्त्रपुष्पाञ्जलिं समर्पयामि। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ओम नमः शिवाय। श्रीरुद्राय नमः। वेदोक्त दिव्य स्वर्णमंत्र पुष्पाञ्जलिं समर्पयामि। भावनया आत्म प्रदक्षिणपूर्वक नमस्कारान् समर्पयामि। ओम छत्रचामराद सर्वोपचार पूजान् समर्पयामि। नमः। ओम नमः शिवाय। ओम नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः। अनेन श्री पार्वती परमेश्वरी समेत पाताल भोगेश्वर स्वामी श्रीरुद्राय नमः। पाताल भोगेश्वराय नमः। श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः। कर्पूरानंदमंगल दिव्य वैभव नीराजनं दर्शयामि। नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि। नमस्करोमि। हर नमः पार्वती पतये हर हर महादेव हर। ध्यानम्। ओम आपातारंभस्थलांत भुवन ब्रह्मांडमा विस्फुरज्योतिस्फाटिकलिंगमौलिविलसत् पूर्णेन्द्रवान्तामृतैः स्तोकाब्दतलः कमीशमनिसमुद्रान् वाकाञ्जपन्न
ध्यायेदीप्सिते सिद्धये धृजविदं विप्राभिषिञ्चेत् शिवं ब्रह्माण्डव्याप्तदेहा भसते मरुचा भासमाना भुजङ्गैः कण्ठे कालाः कवर्गाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षभूषा प्रणतभयहराः शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम् ॐ नमः शिवाय श्री पार्वती परमेश्वरी समेत ॐ श्री पातालभोगेश्वर स्वामिने नमो नमः ॐ शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनश्च मे भद्रश्च मे श्रेयश्च मे वस्यश्च मे यतश्च मे भगश्च मे त्रिविनश्च मे यन्ताश्च मे भक्ताश्च मे क्षेमश्च मे धृतश्च मे विश्वश्च मे महश्च मे वंशश्च मे ज्ञात्रश्च मे सूश्च मे प्रसूश्च मे तीरञ्च मे रजश्च मे अर्जुञ्च मे मृदञ्च मे लक्ष्मञ्च मे रामयच्च मे जीवादश्च मे दीर्घायुत्वञ्च मे मित्रञ्च मे भजञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ओम शांति शांति शांति। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमंजव उदोषिषे नमः। नमस्ते वक्रधन्वने बाहुभ्यां ते नमः। यात यशस्वतमा शिवं बभूवते धनुः शिवासरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तयानस्तनुवासन्तमया गिरिशन्ताभिषाभिषेः यानुषिञ्जरिशन्तहस्ते रुद्रस्यस्तवे शिवाञ्जलित्रताङ्कुर्माभिपुंसि पुरुषं जगतु शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिच्छगलयक्ष्मगुं सुमना असतु अभ्यवोदशिवक्ता प्रथमोदयिव्योऽक्षतु अभिगुश्च सर्वाञ्जभयं सर्वा आस्तयातधान्यः असौ यस्ताम्रोहरणतमभ्रस्वमङ्गलः ये देवापुरुद्राभितोरिक्षुश्रुताः सहस्रतो वैष्णवि इमदे असौर्यो उदर्पतिनीलपुरीभोविनोहितः उदैनं योपादृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानि सर्विष्टामृडयातिनः नमो अस्तनीलग्रीवाय सहस्राक्षाय मेषिषे अथो ये अस्य स्वानमदन्तेभ्यो परं नमः नमं च धन्वस्तुम्भयोरात्रयोज्ञात् यास्ततयः विषवः परासा भगवोपपात् अवदत्यसनस्वं सहस्राक्षसुते शुभे निषेव्य कल्याणां मुखाश्वनस्मना भवात् विस्कन्धनः कपर्दिनो विसर्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वरे परिते धन्वनो हेतिरस्मान् वृणप्तु विश्वतः अथो य इषुभिस्तवारे अस्मन्निधेहितम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय ॐ सदाशिवाय श्रीमन्महादेवाय नमः। ॐ नमो हिरण्यवाहवे सेनाम्ये विशान्तपतये नमो नमो लक्ष्येभ्यो हरिकेशेभ्यः पशूनां नमो नमः सत्पिञ्जराय पुषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमः सत्पिञ्जराय पुषीमते पथीनां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्रायातताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय मनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वानुजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। ॐ नमः शिवाय नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सिमभ्यो नक्तञ्चरभ्य प्रवृन्तानां पतये नमो नमः उष्णीषिने गिरिचराय कुलञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः
आयच्छद्भ्यो सृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्धियद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विद्धियन्तीभ्यश्च वो नमो नमः गणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्योऽर्थकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यः निषादेभ्यश्च वो नमो नमः ईशकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः ॐ नमः शिवाय ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वरशीयसे च नमो वृद्धाय च समृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्धाय च नमो जघन्याय च उथ्न्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुसेनाय च सुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरुथिने च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च ॐ नमो दुन्दुभयाय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषधिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लीप्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेध्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ॐ हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमस्तीर्थ्याय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च तरणाय च नमः आतार्याय च लाद्याय च नमः शिष्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च ॐ नमः हिरण्याय च प्रवत्स्याय च नमः किपुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च दृष्ट्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च शून्याय च नमः पन्याय च वर्णशद्याय च नमो पौरमाणाय च भिघ्नते च नमः आख्यतते च प्रख्यतते च नमो वक्रिकेभ्यो देवागुंहृतयेभ्यो नमो विक्षीणकेभ्यो नमो विचन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः
ఓం ద్రాపే అంధస్పతే దరిద్రన్నేలలోహితా ఏషాం పురుషాణాం ఏషాం పశూనాం మాభేర్మా రోమో ఏషాం కించనా మమతు యాతే రుద్ర శివాతనో శివా విశ్వాహ భేషజీ శివాద్రస్య భేషజీ తయానో మృడజీవసే ఇమాం రుద్రాయ తపసే కపర్దినే క్షయద్వీరాయ ప్రభరామహే మతిం యథా శమసద్విపదే చతుష్పదే విశ్వం ముష్టంగ్రామే అస్మిన్ననాతురం మృడానో రుద్రోతనో మయస్కృతి క్షయద్వీరాయ నమసా విధేమతే యచ్చంచయాశ్చమునరాయ చే పితా తదస్యామ तव रुद्रप्रणीतौ मानो महान्तमुतमानोऽर्धकं मान उक्षन्त मुतमान उक्षितं मानवधीः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषरीरिषः वीरान् मानो रुद्रभावितोऽवधीरः विष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो देव ब्रूह यथा च न शर्म यथा विपर्हा सहस्रगंगर्तसदैवानं मृतन्न भीम मुपहत्रमुग्रं मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेना परनो रुद्रस्य हेतुर्प्रणक्तपरित्वेषस्य दुर्मतिरथायोः अवस्थिरा मुखवद्भ्यस्तनुष्व मेढवस्त्वकायतनयाय मृडया मेढस्तमशिवतमशिवो नः सुमना परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रवं हेतयोऽन्यमस्मिन्निव पन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयावशिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु बिबतो जुनानो ये पथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निसंगिणः य एतावन्तश्च भूयापुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजनेव धन्वानि तन्मसि ॐ नमो अद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये द्वियेषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते न मृडयन्तु ते जन्तुष्मो यश्च नो द्वेयस्थितं वो जम्भे दधामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि यमामृतातु ॐ एते सहस्रमयितं पाशा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां निरन्धिरसुरुद्रोमा विशान्तकः तेनान्नेनाप्यायुस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवोम् ॐ अग्ना विष्णो सजोषसेमावद्धन्तवाङ्गिरः युम्नैर्वाजभ्रागतम् ॐ वाजश्च मे प्रसवश्च मे प्रजतिश्च मे प्रसदिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पाणश्च मे ज्ञानश्च मे सुश्च मे चित्तञ्च माधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे च राजम आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे हिङ्गानि च मे स्थानि च मे परूपंसि च मे शरीराणि च मे ॐ
धियश्चियञ्च माधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरस्मा च मे द्राभ्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे दनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मे अर्थं च मे अधीश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे समतिश्च मे ओम शंच मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीरं च मे लयश्च मे अर्धं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुखं च मे शयं च मे सुषा च मे सुदिनं च मे ओम शान्ति शान्ति शान्तिः ओम दक्षिणयोरावृणीमहे गातं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातुभेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वाप्यतिष्ठत्तशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् अमृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमातोज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यग्रामच्छासनानशने अभि तस्मात् विराट जायता विराजोऽधिपूरुषः स जातोऽत्यरिच्यताश्च भूमि मथा पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्धमः शरद्धभिः सप्तास्यासन् परिधयः त्रिसप्तसमितः पृताः देवा यज्ञं तन्वानाः अबद्धनं पुरुषं पशुं तं यज्ञं बर्हिष प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वभूतः संहृतं प्रसदाज्यं पशुपुस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः अर्थः सामान्यजज्ञिरे छन्दागुंसजज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावो हजज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कथिथाप्यकल्पयन् मुखं किमस्य कौ बाहु का गुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः पृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्या भूमिर्दशश्रोत्रादु तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा चहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयतन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथक्यैर्सात्
साक्षात् विश्वकर्मणः समवर्तताधि तस्य त्वष्ट्रा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च वप्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञवतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगात भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः सामे शान्ता शुचगुं शमयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौ शान्तिर्दिशः शान्ति अवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्ति चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्ति रोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्ति रजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः न मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्विक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अहं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ रमयुतं भाषा मृत्योमृत्याय हन्तवे तां यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसुरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो सर्वापमृत्युर्नश्यत्यायुर्वर्धतां दीर्घमायुः ॐ त्रयंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमयुतं वासा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वा नव यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीरुद्राय नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् श्री ओं नमः शिवाय ओं ज्येष्ठाय नमः श्रीरुद्राय नमः वस्त्रं समर्प्य श्री गन्धान् धारयामि ओम भीमस्य देवस्य पत्न्यै नमः महतो देवस्य पत्न्यै नमो नमः निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः
ऊर्ध्वलिंगाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिंगाय नमः हिरण्याय नमः हिरण्यलिंगाय नमः ओम सुवर्णाय नमः ओम सुवर्णलिंगाय नमः ओम दिव्याय नमः ओम दिव्यलिंगाय नमः ओम भवाय नमः ओम भवलिंगाय नमः ओम सर्वाय नमः ओम सर्वलिंगाय नमः ओम शिवाय नमः ओम शिवलिंगाय नमः ओम प्रथमं शैलपुत्र्यै नमः द्वितीयं ब्रह्मचारिण्यै नमः तृतीयं चन्द्रघण्टायै नमः पुष्माण्डे चतुर्थायै नमः ओम पंचमं स्कन्दमात्रे नमः षष्ठं गात्यायिन्यै नमः सप्तमं कालरात्र्यै नमः अष्टमं महागौर्यै नमः नवमं सिद्धिदात्र्यै नमः श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै नमो नमः ओम श्रीरुद्राय नमः ओम उमारुद्राय नमः स्नार्थं कदलीफलपूर्वक नारिकेल चक्रपूर्वक शुष्क खज्जूर समेत शुष्क द्राक्षान्नवेदयं प्राणाय स्वाहा पानाय स्वाहा म्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि दिव्य वैभव निराजनंदरसयामि निराजनांतरे शुद्धाचम्यं समर्पयामि नमस्करोमि ओम श्री